ॐ श्री गणेशाय नमः। अथ श्री महामृत्युञ्जय स्तोत्रम् विनियोगः। ॐ अस्य श्री महामृत्युञ्जय स्तोत्रमन्त्रस्य श्री मार्कण्डेय ऋषिः अनुष्टुप् छन्दः। श्री मृत्युञ्जयो देवता गौरी शक्तिः मम सर्वारिष्ट समस्त मृत्यु शान्त्यर्थं सकलेश्वर प्राप्त्यर्थं जपे विनियोगः। अथ ध्यानम्। चन्द्रार्काग्नि विलोचनं स्मितमुखं पद्मद्वयान्त स्थितं मुद्रापाशमृगाक्षसत्रविलस्तपाणिं हिमांशुप्रभम् कोटिन्दुप्रगलत्सुधाप्लुततमं हारिदिभूषोज्ज्वलम् कान्तं विश्वविमोहनं पशुपतिं मृत्युञ्जयं भावयेत्। ॐ रुद्रं पशुपतिं स्थाणुं नीलकण्ठं उमापतिं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं कालमूर्तिं कालज्ञं कालनाशनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। नीलकण्ठं विरूपाक्षं निर्मलं निलयप्रदं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। वामदेवं महादेवं लोकनाथं जगद्गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। देवदेवं जगन्नाथं देवेशं वृषभध्वजं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। त्रक्षं चतुर्भुजं शान्तं जटामकुटधारिणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। भस्मोदधूलितसर्वाङ्ग नागाभरणभूषितं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनन्तं व्ययं शान्तम् अक्षमालाधरं हरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। आनन्दं परं नित्यं कैवल्यपददायिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अर्धनारीश्वरं देवं पार्वती प्राणनायकं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। प्रलयस्थितिकर्तार मादिकर्तारमीश्वरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। व्योमकेशं विरूपाक्षं चन्द्रार्धकृतशेखरं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। गङ्गाधरं शशिधरं शङ्करं शूलपाणिनं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। अनाथः परमानन्तं कैवल्यपदगामिनी नमामि शिरसा देवं किं नो मृत्युः करिष्यति। स्वर्गापवर्गदातारं सृष्टिस्थित्यन्तकारणं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। कल्पायुर्देहि मे पुण्यं यावदायुर्रोगतां नमामि शिरसा देवं किं नो मृत्युः करिष्यति।
शिवसेनां महादेवं वामदेवं सदाशिवं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। उत्पत्तिस्थितिसंहार कर्तारम् ईश्वरं गुरुं नमामि शिरसा देवं किं नो मृत्युः करिष्यति। मार्कण्डे कृतं स्तोत्रं यः पठेच्च वत्सन्निधौ तस्य मृत्युभयं नास्ति नाग्निचोरभयं क्वचित्। शतावर्तं प्रकर्तव्यं सङ्कटे कष्टनाशनं शुचिर्भूत्वा पठेत् स्तोत्रं सर्वसिद्धिप्रदायकम्। मृत्युञ्जय महादेव त्राहि मां शरणागतं जन्ममृत्युजरारोगे पीडितं कर्मबन्धनैः। तावत्सवद्गतः प्राणस्त्वविचेतोऽहं सदा मृड इति विज्ञापये देवेशं त्र्यम्बकाख्यमनुं जपेत्। नमः शिवाय साम्बाय हरये परमात्मने प्रणतक्लेशनाशाय योगिनां पतये नमः। श्रीपितृस्तोत्रम् अर्चितानां मूर्तानां पितॄणां दीप्ततेजसां नमस्यामि सदा तेषां ध्यानिनां दिव्यचक्षुषाम्। इन्द्रादीनां च नेतारो दक्षमारीच्योऽस्तथा सप्तऋषीणां तथा निशां तान् नमस्यामि कामदान्। मन्वादीनां च नेतारः सूर्याचन्द्रमसोस्तथा तान् नमस्यामहं सर्वान् पितॄनप्युदधावपि। नक्षत्राणां ग्रहाणां च वायव्यग्न्योर्भसस्तथा ध्यावा पृथ्वी वो व्योश्च तथा नमस्यामि कृताञ्जलिः। देवर्षीणां च नेतॄंश्च च सर्वलोक नमस्कृतान् अक्षयस्य सदा दातॄन् नमस्येऽहं कृताञ्जलिः। प्रजापतिः कश्यपाय सोमाय वरुणाय च योगेश्वरेभ्यश्च सदा नमस्यामि कृताञ्जलिः। नमो गणेभ्यः सप्तभ्यः तथा लोकेषु सप्तसु स्वयंभुवे नमस्यामि ब्रह्मणे योगचक्षुषे। सोमाधारान् पितृगणान् योगमूर्तिधरांस्तथा नमस्यामि तथा सोमं पित्रं जगतामहम्। अग्निरूपांस्तथैवान्यान् नमस्यामि पितॄनहम्। अग्निशोममयं विश्वं यत् एतद् शेषतः ये तु तेजसी ये चेते सोमसूर्याग्निमूर्तयः जगत्स्वरूपिणी श्रैव तथा ब्रह्मस्वरूपिणः। तेभ्योऽखिलेभ्यो योगिभ्यो
नमस्कृत्यः पितृभ्यो यथा मनसः नमो नमो नमस्तेस्तु प्रसीदन्तु स्वधा भुजः। श्रीकालभैरव अष्टकम्। देवराज सेव्यमान पावनाङ्घ्रि पङ्कजम् व्यालक्य सूत्रमिन्दु शेखरं कृपाकरम् नारदादि योगिवृन्द वन्दितं दिगम्बरम् काशिकापुराधिनाथ कालभैरवं भजे। भानुकोटिभास्वरं भवाब्धितारकं परं नीलकण्ठम् ईप्सितार्थ दायकं त्रिलोचनम् कालकालम् अम्बुजाक्षम् अक्षशूलम् अक्षरम् काशिकापुराधिनाथ कालभैरवं भजे। शूलटङ्कपाशदण्ड पाणिमादिकारणम् श्यामकायम् आदिदेवम् अक्षरं निरामयम् भीमविक्रमं प्रभुं विचित्रताण्डवप्रियम् काशिकापुराधिनाथ कालभैरवं भजे। धर्मसेतुपालकं त्वधर्ममार्गनाशकं कर्मपाशमोचकं सुशर्मदायकं विभुम् सुवर्णवर्णशेषपाशशोभिताङ्गमण्डलम् काशिकापुराधिनाथ कालभैरवं भजे। रत्नपादुकाप्रभाभिरामपादयुग्मकम् नित्यम् अतिद्वयम् इष्टदेवतं निरञ्जनम् मृत्युदर्पनाशनं करालद्रंशमोक्षणम् काशिकापुराधिनाथ कालभैरवं भजे। भूतसङ्घनायकं विशालकीर्तिदायकं काशीवासलोक पुण्यपापशोधकं विभुम् नीतिमार्गकोविदं पुरातनं जगत्पतिं काशिकापुराधिनाथ कालभैरवं भजे। कालभैरवाष्टकं पठन्ति ये मनोहरं ज्ञानमुक्तिसाधनं विचित्रपुण्यवर्धनम् शोकमोहदैन्यलोभ कोपतापनाशनं ते प्रयान्ति कालभैरवाङ्गिरी सन्निधिं ध्रुवम्। इति श्रीमच्छङ्कराचार्य विरचितं कालभैरवाष्टकं सम्पूर्णम्।